ராதே கிருஷ்ணா ஓம் ஸ்ரீ சரணம் நமஸ்காரம் நாராயணிமில் இன்னைக்கு தொண்ணூற்றி ரெண்டாவது தசகம் படிக்கலான் இருக்கேன் கர்மமும் பக்தியும் ஒன்றாவது ஸ்லோகத்துக்கு போகலாமா ஓம் ஸ்ரீ ஹரே நமஹ ஸ்ரீ சரணம் வேதை சர்வாணி கர்மான் अपलपरतया वर्णितानीति बुद्ध्वा तानि त्वय्यर्पितान्येव हि समनुचरन् यानि नैष्कर्म्यमीश मा भूत्वे दैर्निषित्ते कुहचिदपि मनः कर्मवाचां प्रवृत्तिः दुर्वर्जम चेदवाप्त तदपि खलु भव त्यर्पये चित् प्रकाशे इन दूर पड़ रहे वेद सर्वाणी कर्माणा फल परतया वर्णिता नीति बुद्ध्वा तानि त्वय्यर्पितान्ये वही समुचरणी नैष्कर्म्य मीश मा भूत निशिते कुहचिदि मन कर्म वाचा प्रवृत्ति दुर्वर्ज चेतवा दुर्वर्ज चेदवा तदपि खलु भव यपये चित्रकाशें रंढवद श्लोकम ईश्वर्य कर्म योगह तव भजनमयह तत्र चाभिष्ट मूर्तिम हृद्यां सत्वैकरूपां दृशदि हृदि मृत्यु

यस्वन्य कर्मयोग तब भजनम त्र चा भीषमूति हृदया सत्व कर हृदय हृदय क्वाय्वा पुष्पैर्गंधन अभी च शक्ति भक्तिपूत तो निपरिया विदध दूसरा भजेह मून्व श्लोक स्त्रीशूद्रकता श्रवण विरिता आसता ते दयार्हाः त्वत्पादासन्नयातान् द्विजकुलजनुषो हन्त शोषां यशान्तान् वृत्त्यर्थं ते यजन्तो बहु कथितमपि त्वामना कर्णयन्तो दृप्ता विद्याभिजातैः किमु न विदधते तादृशौ मा कृतामा स्त्रीशूद्राः त्वत्कथादि श्रवणविरहिताः आसता ते दयार्हाः त्वत्पादा सन्नयातान् द्विजकुलजनशो हंत शोषाम यशांता वृत्यर्थं ते यजन्तो बहु कथितमपि त्वामनाकर्णयन्तो दृप्ता विद्याभिजाते किमु न विदधते तादृशं मा नागाव श्लोकम् पापोऽयं कृष्णरामेत् अभिलपति निजं गूहितुं दुश्चरित्रं निर्लज्जस्यास्य वाचा बहुतरकथनीयानि मे विघ्नितानि भ्राता भजति किल विष्णुमित्तं बुधास्ते निन्दन्त्युच्चैर्हसन्ति त्वयि निहितमतीं तादृशौ मा कृतामा पापोऽयं कृष्णरामेत् अभिलपति निजं गूहितुं दुश्चरित्रम् निर्लज्जस्यास्य वाचा बहुतरकथनि यानि मे विघ्नितानि भ्राता मे वन्ध्यशीलो भजति किल सदा विष्णुमित्तौ बुधां निन्दन्त्युच्चैर्हसन्ति त्वयि निहितमतीन् तादृशौ मा कृता ऐन्दाव श्लोकम् श्वेतचायं कृते त्वां मुनिवरवपुषं प्रीणयन्ते तपोभिः त्रेतायां स्कृक्सुवात्यङ्कितमरुणतनुं यन्यरूपं यजन्ते सेवन्ते तन्त्रमागैः विलसदरि द्वापरे श्यामलागौ नीलं सङ्गीतनाद्यैः इह कलिसमये मानुषा स्वा भजन्ते श्वेतचायं कृते मुनिवरवपुषं प्रीणयन्ते तपोभिः त्रेतायां सुक्षुवाद्यङ्कितमरुणतनुं यन्यरूपं यजन्ते सेवन्ते तन्त्रमार्गैः विलसदरिगदं। गदं द्वापरे श्यामलाङ्गं नीलं सङ्गीतनाद्यैः कलिसमये मानुषास्वां भजन्ते ആറാമത്തെ ശ്ലോകം സോയം കാണി മുരരിപ്പൊ എത്ര സങ്കീർത്ത നിരത്നൈരേവർഗൈ അഖിളധനചിരാ പ്രസം ഭജന് ജാദ്രേതൃതോ അപ്പം കിള കലൗ सम्भवं कामयन्ते दैवा तत्रैव जातान् विषयविशरसै मा विभो वञ्चयास्मान् सोऽयं कालेयकालो जयति मुररिपो यत्र सङ्कीर्तनाद्यैः निर्यत्नैरेव मार्गैः अखिलधनचिरा भजन्ते जाता श्रेता कृतातो अपि हि किल कलौ सम्भवं कामयन्ते दैवा तत्रैव जातान् विषयविशरसैः మా విభో వంచయాస్ ఏడా శ్లోక భస్కల స్యుద్రమిళ భువి తో భూరిశస్త్రచో కేరీం తామ్రపర్ణి అనుఖిల కృతమా ప్రతీచీ मामप्येतदन्तद्भवमपि च विभो किञ्चिदञ्जत्रसं त्वया शापाशैर्निबध्य भ्रमय न भगवन् पूरय त्वन्निषेवा भक्तास्तावत्कलौ स्युः द्रमिलभुवि ततो पूरी शस्त्रचोचे कावेरी ताम्रपर्णी तांम्र पर निमन किलक्रुतमालाम च पुण्यां प्रति चिम हामामा पितादंतर भवमा पिचविभो भगवन पूरय त्वन्निषेवा एतावद् श्लोकं दृष्ट्वा धर्मदृहन्तं कलिमपकरुणौ ब्राह्महीक्षित् परीक्षित् हन्तुं व्याकृष्टकोपि न विनिहितवान् सारवेदी गुणां त्वत्सेवात्याशुसिद्ध्ये दशदिह न तथा त्वत्परे चैष यत्तु प्रागेव रोगादिभिः अपहरते तत्र शिक्षयैनौ दृष्ट्वा धर्मद्रुहं तौ कलिमपकरुणौ ीक्षित् परीक्षित् हन्तुं व्याकृष्टख्गोऽपि न विनिहितवान् सारवेदी गुणांशात् त्वत्सेवा याशुसिद्ध्ये दशदिह न ता त्वत्परे चैष यत्तु प्रागेव रोगादिभिः अपहरते तत्र शिक्षयैनौन्बदावद् श्लोकम् गङ्गा गीता च गायत्र्यपि चतुलसिका गोपिका चन्दनं तत्सालग्रामाभि पूजा परपुरुषतयेकादशी नाम वर्णाः एतान्यश्चाप्य यत्नानैकलिसमये त्वत्प्रसादः प्रवृद्या। क्षिप्रं मुक्तिप्रदानीत्यभिददुर्षयः तेषु मां सज्जयेताः गङ्गा गीता च गायत्यपि च तुलसिका गोपिका चन्दनं तत्सालग्रामाभि पूजा परपुरुषत एकादशी नाम वर्णाः एतान्यष्टाप्य कलिसमये त्वत्प्रसादप्रवृद्ध्या क्षिप्रम् मुक्तिप्रदानीत्यभिददुर्षयः तेषु मां सज्जयेताः पतावद् श्लोकम् देवर्षीणाम् पितॄणामपि न किं करो वासभूमन् योऽसौ सर्वात्मना त्वां शरणमुपगतः सर्वकृत्या निहित्वा तस्योत्पन्नं विकर्मा अखिलमपनुदस् एव चित्तस्थितस्त्वं तन्मे पापो पवनपुरपते रुन्धिभक्तिं प्रणीयाः

தன்மே இந்த பத்து ஸ்லோகங்கள் ரெண்டு ரெண்டு தடவை படிச்சிருக்க இந்த தசகத்தில் நாராயண பட்டத்திரி குருவாயிரப்பனை பார்த்து சொல்றார் எவன் ஒருவன் உலகில் நடைமுறை செயல்கள் அனைத்தையும் பற்றின்றி ஆற்றி அதன் பயனை துறந்து முற்றிலும் தங்களையே சரணமடைந்தவனோ அவன் அதன் பின் தேவர்களுக்கோ ரிஷிகளுக்கோ கடன் பட்டவனாகவோ அடிமையாகவோ ஆவதில்லை ஏனெனில் தாங்கள் அவன் மனதில் இருந்து கொண்டு அவன் மற்ற கர்மங்களை செய்யாமல் விடுத்ததால் உண்டாகும் பாவம் அனைத்தையும் போக்கிவிடுகிறீர்கள் அழித்து விடுகிறீர்கள் குருவாயிரப்பா அப்படிப்பட்ட தாங்கள் எனது முற்பிறவியின் பாவங்களால் விளைந்த தாபங்களை அழித்து தங்களிடம் பக்தியை வளர்த்தருள வேண்டுகிறேன் அப்படின்னு பட்டத்திரி இந்த தசகத்தில் உன்னையே நினச்சுருக்கணும் உன்னை நிறையா பூஜை பண்ணணும் உன்னை பற்றி நிறையா பாடணும் உன் உருவத்தை நான் வழிபடணும் அப்படின்னு நிறைய பூக்களை வச்சும் எல்லா வாசனை திரவியங்களாலும் உனக்கு நிறைய நாள் தினமும் பூஜை பண்ணணும் இப்படி பட்டத்திரி இந்த தசகத்தில் சொல்கிறார் ஓம் ஸ்ரீ ஹரே நமக ஸ்ரீ சரணம் ராதே கிருஷ்ணா ஓம் ஸ்ரீ மகாப்பரிவாச்சரணம் நமஸ்காரம்